शरीरं सुरूपं तदा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतत्ति जातं मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्यादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं विदेशेषु मान्याः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तेन चान्यः मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं क्षेमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं यशो मे गतं दीक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं न भोगे न योगे न वाजिराजे न कान्तामुखे नैव वित्तेषु चित्तं मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये मनश्चेन लग्नं गुरोरग्निपद्मे ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारे च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् इति श्रीशङ्कराचार्यविरचित गुर्वाष्टकं सम्पूर्णम्। ॐ श्रीगुरुभ्यो नमः।